Others. अथ चतुर्थोऽध्यायः श्री सरस्वती जी की पूजा का विधान तथा कवच। श्री नारद उवाच श्रुतं सर्वं मया पूर्वं त्वत्प्रसादात् सुधोपमम् अधुना प्रकृतीनां च व्यस्तं वर्णय पूजनम् कस्या पूजा कृता केन कथं मर्त्ये प्रचारिता केन वा पूजिता का वा केन का वा स्तुता प्रभो तासां स्तोत्रं च ध्यानं च प्रभावं चरितं शुभम् काविकेभ्यो वरो दत्ता तन्मे व्याख्यातुमर्हसि। श्रीनारायण उवाच गणेश जननी दुर्गा राधा लक्ष्मी सरस्वते सावित्री ता सृष्टिविधो प्रकृते पञ्चधा स्मिता असां पूजा प्रसिद्धा च प्रभावा परमाद्भुतः सुधूपमं च चरितं सर्वमङ्गलकारणम् प्रकृत्यां सकलायाश्च तासां च चरितं शुभम् सर्ववक्ष्यामि ते ब्रह्मन् सावधानो निशामया काली वसुन्धरा गङ्गा षष्ठी मङ्गलचण्डिका तुलसी मनसा निद्रा स्वधा स्वाहा च दक्षिणा संक्षिप्तमासां चरितं पुण्यदं श्रुतिसुन्दरं जीवकर्मविपाकं च तच्च वक्ष्यामि सुन्दरम् दुर्गाया सेव राधाय विस्तीर्णं चरितं महत् तद्वत्पश्चात् प्रवक्ष्यामि संक्षेपा क्रमता शृणु। आदौ सरस्वती पूजा श्रीकृष्णेन विनिर्मिता यत्प्रसादान् मुनि श्रेष्ठा मूर्खो भवति पण्डितः आविर्भूता यथा देवी वक्रता कृष्णयोषितः येष कृष्णं कामेन कामुकी कामरूपिणी स च विज्ञाय तद्भावं सर्वज्ञं सर्वमातरं कामुवाच हितं सत्यं परिणामे सुखावहं। श्रीकृष्ण उवाच भज नारायणं साध्वे मदन् सन्ता चतुर्भुजं युवानं सुन्दरं सर्वं गुणयुक्तं च मत्समम् कामकं कमनीनां च तासां च कामपूरकं कोटिकन्दर्पलावर्ण्यं लीलालङ्कृतमीश्वरं कान्ते कान्तं च मां कृत्वा यदि स्थातुमिहेच्छसे ततो वनवती राधा न भद्रं ते भविष्यति यो यस्मात् बलवान् वापि ततो न्ययं रक्षितुं क्षमः कथं परान् साधयते यदि स्वयमनीश्वरः सर्वेश सर्वशा ताहं राधां वादितुमक्षमः तेजसा मत्समासा च रूपेण च गुणेन च प्राणाधिष्ठाते देवी स प्राणं त्यक्तुं च कक्षमः प्राणतोऽपि प्रिया पुत्र केषां वास्ति न कश्चन त्वं भद्रे गच्छ वैकुण्ठं तव भद्रं भविष्यति पतिं तमेश्वरं कृत्वा भूतस्व सुचिरं सुखं लोभमोहकामक्रोध मानहिंसादिवर्जिता तेजसा त्वत्समा लक्ष्मी रूपेण च गुणेन च तया सार्धं तव प्रीत्या स सत्काल प्रयास्यति गौरवं तारिस्तुल्यं करिष्यति द्वयोरपि प्रतिविश्वेषु तां पूजां महतीं गौरवान्वितां मार्गस्य शुक्लपञ्चम्यां विद्यारम्भे च सुन्दरे मानवो मनवो देवां मुनीन्द्राश्च मुमुक्षमः वसवो योगिना सिद्धा नागागन्धर्वराक्षसा मध्वरेण करिष्यन्ते कल्पे कल्पे लयावधि भक्तियुक्ताश्च दत्ता वे चोपचाराणि षोडश कण्वशाखोक्तविधिना ध्यानेन स्तवनेन च
जितेन्द्रिया संगताश्च घटे च पुस्तके च पीत्वा सुवर्णगुटिकां गन्धचन्दनचर्चितां कवचं ते ग्रहीष्यन्ते कण्ठे वा दक्षिणे भुजे पठिष्यन्ते च विद्वांस पूजाकाले च पूजिते इत्युक्त्वा पूजयामास तां देवीं सर्वपूजितां तथा तत्पूजनं चक्रो ब्रह्म विष्णु शिवादयः अनन्तश्चापि धर्मश्च मुनीन्द्रासनकादयः सर्वे देवाश्च मुनयो नृपाश्च मानवादयः बभूव पूजिता नित्यं सर्वलोके सरस्वती। श्रीनारद उवाच पूजा विधानं कवचं ध्यानं चापि निरन्तरं पूजोपयुक्तं नैवेद्यं पुष्पं च चन्दनादिकं वद वेदविदां श्रेष्ठ श्रोतुं कौतूहलं मम वर्तते हृदये शाश्वत् किमिदं श्रुतिसुन्दरम्। श्रीनारायण उवाच शृणु नारद वक्ष्यामि कण्वशाकोक्तपद्धतिं जगन्मातो सरस्वत्या पूजा विधि समन्विताम् माघस्य शुक्लपञ्चम्याम् विद्यारम्भदिनेऽपि च पूर्वेणि समयम् कृत्वा तत्तानि संयता शुचि स्नात्वा नित्यक्रिया कृत्वा घटम् संस्थाप्य भक्तितः स्वशाकोक्तविधानेन तान्त्रिकेण अथवा पुनः गणेशं पूर्वमभ्यर्च्य ततो वेष्टां प्रपूजयेत् ध्यानेन मक्षमाणेन ध्यात्वा बाह्यघटे ध्रुवं ध्यात्वा पुनः षोडशोप आचरेण पूजयेत् प्रति पूजोपयुक्तं नैवेद्यं यच्च वेदनिरूपितं वक्ष्यामि सौम्य तत्किञ्चित् यथाधीतं यथा गमम् नवनीतं दधिक्षीरं लाजाश्चातिललड्डुकम् इक्षुमिक्षुरसं शुक्ला वर्णं पक्वगुणं मधु स्वस्तिकं सरिकरां शुक्ला धान्यसाक्षतमक्षतम् अचिन्नशुक्लधान्यस्य ऋतुकं शुक्लमोदकं कृतसेन्दव संयुक्तं हविष्यानं यथोदितं यवगोधूमचूर्णानां पिष्टकं घृतसंयुतं पिष्टकं स्वस्तिकस्यापि पक्वरम्भफलस्य च परमानं च सघृतं मिष्टान्नं चाशुधोपमं नारिकेलं तल्लकं असेरुं मूलमाद्रकं पक्वरम्भफलं चारु श्रीफलं बदरीफलं कालदेशोद्भवं चारु फलं शुक्लं च संस्कृतम् सुगन्धं शुक्लपुष्पं च सुगन्धं शुक्लचन्दनं नवीनं शुक्लवस्त्रं च शङ्खं च सुन्दरं मुने माल्यं च शुक्लपुष्पाणां शुक्लहारं च भूषणं यादृशं च श्रुतोद्यानं प्रशंसं श्रुतिसुन्दरं सन्निबोध महाभाग भ्रमवञ्जनकारणं सरस्वतीं शुक्लवर्णां सस्मितां सुमनोहरां कोटिचन्द्रप्रभामुष्टा पुष्टश्रीयुक्तविग्रहां पनिशुद्धां सुखाधानां वीणापुस्तकधारिणीं रत्नसारेन्द्रनिर्माणं नवभूषणभूषितां सुपूजितां सुरगणे ब्रह्मविष्णो शिवादिभिः वन्दे भक्त्या वन्दितां च मुनीन्द्रामनुमान वै एवं ध्यात्वा च मूलेन सर्वं दत्त्वा विचक्षणः संस्तूय कवचं धृत्वा प्रणमे दण्डवत् भुवि येषां चेयमिष्टदेवे तेषां नित्यक्रिया मुने विद्यारम्भे च वर्षान्ते सर्वेषां पञ्चमी दिने सर्वोपयुक्तं मूलं च वेदिकाष्टाक्षरपरः येषां यो नोपदेशे वा तेषां स मूल एव च
Saraswati Chaturthyantam Vanidayantameva cha Lakshmi Mayadikam Chaiva Mantroyam Kalpapadapaha Puranarayanaschemam Valmikaya Kripanidhi Pradado Janavetire Purnachetre cha Bharate Vibhudado cha Sukhaya Pushkare Surya Parvani Chandra Parvani Maricho Dado Vakpataye Muda Vrigoste Vadado Tushto Brahma Vadrika Srami Astikasya Jaratkaru Dado Chiro Dasannidho Vivandako Dado Miru Risa Singaya Dhimate Sivakan Vadamunai Gautamaya Dado Muda Suryasya Kyavalkyaya Tathakatyaya Nayacha Desa Paninai Cheva Bharadvajaya Dhimate Dado Sakataya Naya Sutale Valisansade Chatur Lakshya Japeneva Mantra Siddho Bhavendinam Yadi Syan Mantra Siddhohi Brihaspate Samu Bhavet Kavacham Srinu Viprendra Yadjatam Brahmana Pura Vishwa Srashta Vishwa Jayam Vrigave Gandamadane Sri Vrigu Uvata Brahma Brahma Viram Shrestha Brahma Jnana Visharada Sarvajna Sarvajanaka Sarvesa Sarva Pujita Sarasvatyasya Kavacham Prohi Vishwajayam Prabhu Ayatayamam Mantanam Samoha Samyutam Param Sri Brahma Uvacha Srinuvatsa Pravakshami Kavacham Sarva Kamadam Shruti Saram Shruti Sukham Shrutyuktam Shruti Pujitam Uktam Krishnena Goloke Mayam Vrindavane Vane Rasi Swarena Vibhuna Rasi Viras Mandale Ativa Gopaniyam Cha Kalpa Vriksha Samamparam Asruta Bhuta Mantanam Samuhescha Samanvitam Yadritva Bhagavat Sukra Sarva Jetye Supujitah Yadritva Patana Drahman Buddhimascha Vriyaspatihi Patana Dharana Dvagmi Kavindro Valmiko Munihi Svayambhubo Manuschaiva Yadritva Sarva Pujitah Kanadu Bhutama Kanava Panini Sakatayanah Grantham Chakara Yadritva Dakcha Katyayana Svayam Dritva Veda Vivagam Cha Puranani Akilani Cha Chakara Lila Matrena Krishna Dvipayana Svayam Sata Tapasya Samvartu Vasishthascha Parasarah Yadritva Patanat Grantham Yajavalkascha Karasah Nisya Sringo Bharadvaja Chastiko Devalastata Jegi Sabhyo Yayatischa Ritva Sarvatra Pujita Kavachasya Sabiprendra Visireva Prajapatihi Swayam Chandasta Brihati Devata Saradambika Sarvatattva Parijnana Sarvartha Sadhane Sucha Kavita Sucha Sarvasu Viniyoga Prakirtitaha Shri Mrim Saraswatye Swaha Shiro Me Patu Sarvataha Shri Vaja Devataye Swaha Bhalambe Sarvadavatu Om Rim Saraswatye Swahete Srotre Patu Nirantayam Om Rim Rim Bhagavatye Saraswatye Swaha Netra Yugam Sadavatu Em Rim Vagavandini Swaha Nasamme Sarvadavatu Rim Vidyadhistatri Devyai Swaha Choshtam Sadavatu Om Shri Mrim Brahmaye Swahete Danta Pankim Sadavatu Emityaksharu Mantro Mama Kantham Sadavatu Om Shri Mrim Patu Me Grivayam Kandho Me Shrim Sadavatu Om Rim Vidyadhistatri Devyai Swaha Vakta Sadavatu Om Rim Vidyaswarupaye Swaha Me Patu Nabhikam Om Rim Krim Vane Swaheti Mama Hastu Sadavatu Om Sarva Varnatmikaye Swaha
पादयुग्मं सदावतु ओं वागधिष्ठात्रिदेव्यै स्वाहा सर्वं सदावतु ओं सर्वकण्ठवासिन्यै स्वाहा प्राच्यां सदावतु ओं सर्वजिह्वाग्रवासिन्यै स्वाहाग्निदिशि रक्षतु ओं ऐं ग्रीं क्लीं सरस्वत्यै बुद्धजनन्यै स्वाहा सततं मन्त्रराजोऽयं दक्षिणे मां सदावतु ॐ ह्रीं श्रीं त्यक्षरो मन्त्रो देरित्यां सर्वदावतु ॐ ऐं जिह्वाग्रवासिन्यै स्वाहा मां वारुणेवतु ॐ सर्वाम्बिकायै स्वाहा वायव्ये मां सदावतु ॐ ऐं श्रीं क्लीं गद्यवासिन्यै स्वाहा मामुत्तरेवतु ॐ ऐं सर्वशास्त्रवासिन्यै स्वाहा ईशान्यां सदावतु ॐ ह्रीं सर्वपूजितायै स्वाहा चूर्णं सदावतु ॐ ह्रीं पुस्तकवासिन्यै स्वाहा भूमां सदावतु ॐ दन्तवेदरूपायै स्वाहा मां सर्वतोवतु इति ते कथितं विप्र ब्रह्ममन्त्रो गविग्रहम् इदं विश्वजयं नाम कवचं ब्रह्मरूपकम् पुराश्रुतं धर्मवक्त्रात् पर्वते गन्धमादने तव स्नेहान्मया ख्यातं प्रवक्तव्यं न कस्यचित् गुरुभल्यच्च विधिवत् वस्त्रालङ्कारचन्दने प्रणम्यादण्डवद् भूमो कवचं धारयेत् सुधे पञ्चलक्ष जपेनैव सिद्धं तु कवचं भवेत् यदि चाचिद्ध कवचो बृहस्पतिसमो भवेत् महावाग्मीकवीन्द्रश्च त्रैलोक्या विजयी भवेत् शक्नोति सर्वजेतुं च कवचस्य प्रसादतः इदं च कण्वसाकूक्तं कवचं कथितं मुने स्तोत्रं पूजाविधानं च ध्यानं च वन्दनं शृणु ॐ श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्र्यां संहितायां नवमस्कन्धे सरस्वतीस्तोत्रपूजा कवचादिवर्णनं नाम चतुर्थोऽध्यायः सम्पूर्णम्।